मिथ्या जगन्माया। रूढा विद्या जगन्माया। रूढा विद्या जगन्माया। रूढा विद्या जगन्माया। देहे स्थिध्वान्तरूपिणी। देहे स्थिध्वान्तरूपिणी। देहे स्थिध्वान्तरूपिणी। देहे स्थिध्वान्तरूपिणी। तद्वारकः प्रकाशश्च। तद्वारकः प्रकाशश्च। तद्वारकः प्रकाशश्च। तद्वारकः प्रकाशश्च। गुरुशब्देन कथ्यते। गुरुशब्देन कथ्यते। गुरुशब्देन कथ्यते। गुरुशब्देन कथ्यते। रूढा विद्या जगन्माया देहे स्थिध्वान्तरूपिणी। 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 तद्वारकः प्रकाशश्च गुरुशब्देन कथ्यते। तद्वारकः प्रकाशश्च गुरुशब्देन कथ्यते। तद्वारकः प्रकाशश्च गुरुशब्देन कथ्यते। तद्वारकः प्रकाशश्च गुरुशब्देन कथ्यते। रूढा विद्या जगन्माया देहे स्थिध्वान्तरूपिणी। तद्वारकः प्रकाशश्च गुरुशब्देन कथ्यते। रूढा विद्या जगन्माया देहे स्थिध्वान्तरूपिणी। तद्वारकः प्रकाशश्च गुरुशब्देन कथ्यते। रूढा विद्या जगन्माया देहे स्थिध्वान्तरूपिणी। तद्वारकः प्रकाशश्च गुरुशब्देन कथ्यते। रूढा विद्या जगन्माया देहे स्थिध्वान्तरूपिणी। तद्वारकः प्रकाशश्च गुरुशब्देन कथ्यते। रूढा विद्या जगन्माया देहे स्थिध्वान्तरूपिणी। तद्वारकः प्रकाशश्च गुरुशब्देन कथ्यते। रूढा विद्या जगन्माया देहे स्थिध्वान्तरूपिणी। तद्वारकः प्रकाशश्च गुरुशब्देन कथ्यते। रूढा विद्या जगन्माया देहे स्थिध्वान्तरूपिणी। तद्वारकः प्रकाशश्च गुरुशब्देन कथ्यते। रूढा विद्या जगन्माया देहे स्थिध्वान्तरूपिणी। तद्वारकः प्रकाशश्च गुरुशब्देन कथ्यते। रूढा विद्या जगन्माया देहे स्थिध्वान्तरूपिणी। तद्वारकः प्रकाशश्च गुरुशब्देन कथ्यते। रूढा विद्या जगन्माया देहे स्थिध्वान्तरूपिणी। तद्वारकः प्रकाशश्च गुरुशब्देन कथ्यते। जय गुरु। यदङ्घ्रिकमलद्वन्द्वं। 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 द्वन्द्वतापनिवारकम्। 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 तारकं भवसिन्धोश्च। तारकं भवसिन्धोश्च। तारकं भवसिन्धोश्च। तारकं भवसिन्धोश्च। तं गुरुं प्रणमाम्यहम्। तं गुरुं प्रणमाम्यहम्। तं गुरुं प्रणमाम्यहम्। तं गुरुं प्रणमाम्यहम्। यदङ्घ्रिकमलद्वन्द्वं द्वन्द्वतापनिवारकम्। यदङ्घ्रिकमलद्वन्द्वं द्वन्द्वतापनिवारकम्। यदङ्घ्रिकमलद्वन्द्वं द्वन्द्वतापनिवारकम्। यदङ्घ्रिकमलद्वन्द्वं द्वन्द्वतापनिवारकम्। तारकं भवसिन्धोश्च तं गुरुं प्रणमाम्यहम्। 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 यदङ्घ्रिकमलद्वन्द्वं द्वन्द्वतापनिवारकम्। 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 तारकं भवसिन्धोश्च तं गुरुं प्रणमाम्यहम्। जय गुरुदत्त। देहि ब्रह्म भवेद्यस्मात्। देहि ब्रह्म भवेद्यस्मात्। देहि ब्रह्म भवेद्यस्मात्। देहि ब्रह्म भवेद्यस्मात्। तदिदानीं प्रकाशये। तदिदानीं प्रकाशये। तदिदानीं प्रकाशये। तदिदानीं प्रकाशये। सर्वपापविशुद्ध। అదేనండి. అదేనండి అదేనండి. సర్వ పాప విశుద్ధాత్మా. సర్వ పాప విశుద్ధాత్మా. సర్వ పాప విశుద్ధాత్మా. సర్వ పాప విశుద్ధాత్మా. శ్రీ గురోః పాద సేవనాత్. శ్రీ గురోః పాద సేవనా. శ్రీ గురోః పాద సేవనాత్. శ్రీ గురోః పాద శ్రీ గురోః పాద సేవనా. పాద దించేసే. శ్రీ గురోః పాద సేవనాత్. శ్రీ గురోః పాద సేవనాత్. శ్రీ గురోః పాద సేవనాత్. శ్రీ గురోః పాద సేవనాత్. దేహీ బ్రహ్మ భవేద్యస్మాత్ తదిదానీం ప్రకాశయే. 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 సర్వ పాప విశుద్ధాత్మా శ్రీ గురోః పాద సేవనాత్. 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 దేహీ బ్రహ్మ భవేద్యస్మాత్ తదిదానీం ప్రకాశయే. సర్వ పాప విశుద్ధాత్మా శ్రీ గురోః పాద సేవనాత్. దేహీ బ్రహ్మ భవేద్యస్మాత్ తదిదానీం ప్రకాశయే. సర్వ పాప విశుద్ధాత్మా శ్రీ గురోః పాద సేవనాత్. దేహీ బ్రహ్మ భవేద్యస్మాత్ తదిదానీం ప్రకాశయే. సర్వ పాప విశుద్ధాత్మా శ్రీ గురోః పాద సేవనాత్. దేహీ బ్రహ్మ భవేద్యస్మాత్ తదిదానీం ప్రకాశయే. సర్వ పాప విశుద్ధాత్మా శ్రీ గురోః పాద సేవనాత్. దేహీ బ్రహ్మ భవేద్యస్మాత్ తదిదానీం ప్రకాశయే. సర్వ పాప విశుద్ధాత్మా శ్రీ గురోః పాద సేవనాత్. దేహీ బ్రహ్మ భవేద్యస్మాత్ తదిదానీం ప్రకాశయే. సర్వ పాప విశుద్ధాత్మా శ్రీ గురోః పాద సేవనాత్. దేహీ బ్రహ్మ భవేద్యస్మాత్ తదిదానీం ప్రకాశయే. సర్వ పాప విశుద్ధాత్మా శ్రీ గురోః పాద సేవనాత్. దేహీ బ్రహ్మ భవేద్యస్మాత్ తదిదానీం ప్రకాశయే. సర్వ పాప విశుద్ధాత్మా శ్రీ గురోః పాద సేవనాత్. దేహీ బ్రహ్మ భవేద్యస్మాత్ తదిదానీం ప్రకాశయే. సర్వ పాప విశుద్ధాత్మా శ్రీ గురోః పాద సేవనాత్. జై గురుదత్. గురోః పాదోదకం పీత్వా. గురోః పాదోదకం పీత్వా. గురోః పాదోదకం పీత్వా. गुरोः पादोदकं पीत्वा। धृत्वा शिरसि पावनम्। धृत्वा शिरसि पावनम्। धृत्वा शिरसि पावनम्। धृत्वा शिरसि पावनम्। सर्वतीर्थावगाहस्य। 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 सम्प्राप्नोति फलं नरः। सम्प्राप्नोति फलं नरः। सम्प्राप्नोति फलं नरः। सम्प्राप्नोति फलं नरः। गुरोः पादोदकं पीत्वा धृत्वा शिरसि पावनम्। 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 सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः। सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः। सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः। सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः। गुरोः पादोदकं पीत्वा धृत्वा शिरसि पावनम्। सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः। गुरोः पादोदकं पीत्वा धृत्वा शिरसि पावनम्। सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः। गुरोः पादोदकं पीत्वा धृत्वा शिरसि पावनम्। सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः। गुरोः पादोदकं पीत्वा धृत्वा शिरसि पावनम्। सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः। गुरोः पादोदकं पीत्वा धृत्वा शिरसि पावनम्। सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः। गुरोः पादोदकं पीत्वा धृत्वा शिरसि पावनम्। सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः। गुरोः पादोदकं पीत्वा धृत्वा शिरसि पावनम्। सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः। गुरोः पादोदकं पीत्वा धृत्वा शिरसि पावनम्। सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः। गुरोः पादोदकं पीत्वा धृत्वा शिरसि पावनम्। सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः। जय गुरु। शोषणं पापपङ्कस्य। शोषणं पापपङ्कस्य। शोषणं पापपङ्कस्य। शोषणं पापपङ्कस्य। दीपनं ज्ञानतेजसः। दीपनं ज्ञानतेजसः। दीपनं ज्ञानतेजसः। दीपनं ज्ञानतेजसः। गुरोः पादोदकं देवी। गुरोः पादोदकं देवी। गुरोः पादोदकं देवी। गुरोः पादोदकं देवी। संसारार्णवतारकम्। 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 సంసారార్ణవతారకం. తా దగ్గర అక్కడ ఒక పదం అయిపోతుంది కదా మధ్యలో, అది మీరు నవతారకం లాగా వస్తుంది. సంసార నవతారకం, నవతారకం లాగా వస్తుంది, అది విడగొట్టినట్టు. సంసారార్ణవతారకం. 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 శోషణం పాపపంకస్య దీపనం జ్ఞానతేజసః. శోషణం పాపపంకస్య దీపనం. శోషణం పాపపంకస్య దీపనం అని అంటున్నారండి, వినపడుతుంది. శోషణం పాపపంకస్య దీపనం జ్ఞానతేజసః. శోషణం పాపపంకస్య దీపనం జ్ఞానతేజసః. శోషణం పాపపంకస్య దీపనం జ్ఞానతేజసః. గురోః పాదోదకం దేవి సంసారార్ణవతారకం. గురోః పాదోదకం దేవి సంసారార్ణవతారకం. గురోః పాదోదకం దేవి సంసారార్ణవతారకం. గురోః పాదోదకం దేవి సంసారార్ణవతారకం.